ॐ श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम्। देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद् गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरातानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः। अथ ध्यानम्। वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम भयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्म निधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मा शुचिं स्वाहां स्वधां सुधां धन्या हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम्। अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालां धरां देवीं पद्मिनी पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियम् भास्करी विल्लुनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्या शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षः स्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं
ब्रह्म विष्णु शिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मोन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृतकमलवासिनी विश्वमातः श्रीरोदजे कमलकोमलगर्भ गौरि लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत विद्वान् षड्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगात् अन्ते सामुज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम् ॐ श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम् देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद् गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरातानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः अथ ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम भयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पंकज शंख पद्म निधिभिः युक्तां सदा शक्तिभिः सरसिज नयने सरोज हस्ते धवलतरांशुक गंधमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरि प्रसीद मह्यम् ओम प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मा शुचिं स्वाहां स्वधां सुधां धन्या हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसंभवाम्
अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालां धरां देवीं पद्मिनी पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियम् भास्करी विल्लुनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्या शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षः स्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मोन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृतकमलवासिनी विश्वमातः श्रीरोदजे कमलकोमलगर्भ गौरि लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत विद्वान् षड्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगात् अन्ते सामुज्यमाप्नुयात् प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम् ॐ श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम् देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद् गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरातानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन
देवी प्रत्यक्षदायकम्। तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता। क्लीं बीजपदमित्युक्तम् शक्तिस्तु भुवनेश्वरी। अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः। अथ ध्यानम्। वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां। हस्ताभ्याम् भयप्रदां मणिगणैः नानाविधैः भूषितां। भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां। पार्श्वे पङ्कजशङ्खपद्म निधिभिः युक्तां सदा शक्तिभिः। सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मा शुचिं स्वाहां स्वधां सुधां। धन्या हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीम्। अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं। नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम्। अनुग्रहपरां बुद्धिं अनघां हरिवल्लभाम्। अशोकाममृतां दीप्तां लोकशोकविनाशिनीम्। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीं। पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां। पद्ममालां धरां देवीं पद्मिनी पद्मगन्धिनीं। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां। नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं। चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम्। आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं। प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियम्। भास्करी विल्लुनिलयां वरारोहां यशस्विनीं। वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं। धनधान्यकरीं सिद्धिं श्रेणसौम्या शुभप्रदां। नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां। शुभां हिरण्यप्राकारां समुद्रतनयां जयां। नमामि मङ्गलां देवीं विष्णुवक्षः स्थलस्थितां। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां। दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं। नवदुर्गां महाकालीं ब्रह्म विष्णु शिवात्मिकां। त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां। श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मोन्द्रगङ्गाधरां। त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। मातर्नमामि कमले कमलायताक्षि। श्रीविष्णुहृतकमलवासिनी विश्वमातः। श्रीरोदजे कमलकोमलगर्भ गौरि लक्ष्मी प्रसीद सततं समतां शरण्ये। त्रिकालं यो जपेत विद्वान् षड्मासं विजितेन्द्रियः। दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत यत्नतः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं। येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः। भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम्। अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले।
दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं सतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगात् अन्ते सामुज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम् ॐ श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम् देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद् गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरातानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः अथ ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम भयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्म निधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मा शुचिं स्वाहां स्वधां सुधां धन्या हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालां धरां देवीं पद्मिनी पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियम् भास्करी विल्लुनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्या शुभप्रदां
नृपवे स्म गतानन्दाम् वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षः स्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्म विष्णु शिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मोन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृतकमलवासिनी विश्वमातः श्रीरोदजे कमलकोमलगर्भ गौरि लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत विद्वान् षड्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगात् अन्ते सामुज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तयेत् देवीं सर्वाभरणभूषिताम् ॐ श्रीलक्ष्मी अष्टोत्तरशतनाम स्तोत्रम् देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदम् राजवश्यकरं दिव्यं गुह्याद् गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरातानां निधीनां नित्यदायकम् समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकम् तव प्रीत्याद्य वक्ष्यामि समाहितमना शृणु अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः अथ ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यां भयप्रदां मणिगणैः नानाविधैः भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्म निधिभिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां
श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मा शुचिं स्वाहां स्वधां सुधां धन्या हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसंभवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीम् नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालां धरां देवीं पद्मिनी पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखी प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्यां वरां श्रियम् भास्करी विल्लुनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्या शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षः स्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मोन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृतकमलवासिनी विश्वमातः श्रीरोदजे कमलकोमलगर्भ गौरि लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत विद्वान् षड्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा तु विपुलान् भोगात् अन्ते सामुज्यमाप्नुयात् प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तयेद् देवीं सर्वाभरणभूषिताम्